अथर्वेदे द्वितीयाष्टके प्रथमोऽध्यायः। ॐ प्रवः पान्तं रघुमन्यवोऽन्धो यज्ञं रुद्राय मीढुषे भरद्रम् दिवो अस्तोष्य सुरस्य वीरैरिषुध्येव मरुतो रोदस्योः पत्नीव पूर्वभूतिं वा वृषध्या उषा सारक्ता पुरुषा विदाने स्तरीर्नात्कं युतं वसाना सूर्यस्य श्रिया सुदृशी हिरण्यैः ममत्तु नः परिज्मावसर्हा ममत्तु वातोः अपां वृषण्वान् शिशीतमिन्द्रापर्वतायुपन्नस्तन्नो विश्वे परिवस्यन्तु देवाः उदत्या मे यशसा श्वेतनायैव्यन्तापान्तौ शिजोहुपद्यैः प्रभो नवातमपाङ्कृणध्वम् प्रमातरारास्ति नस्यायोः आवोरुवण्युमौ शिजोहुपद्यै घोषे वशंसमर्जुनस्य नंशे प्रवः पूष्णे दावनाम् अच्छावोचेय वसुतादिमग्नेः श्रुतम् मे मित्रावरुणाः वेमोदः श्रुतम् सदने विश्वतस्वीम् श्रोतु न श्रोतुरादिः सुश्रोतुः सुक्षेत्रा सिन्धुरद्भिः स्तुषे सा वाम् वरुणमित्ररातिर्गवाम् शता वृक्षयामेषु वज्रे श्रुतरथे प्रियरथे दधानाः सद्यः पुष्टिन्निरुन्धानासो अग्मन् अस्य स्तुषे महिमघस्य राधः स चासने मनमुषः सुवीराः जनो यः वज्रेभ्यो वाजिनीवानश्वावतो रथिनो मह्यम् सूरिः जनो यो मित्रावरुणावभिधृगवो नवाम् सुनोत्यक्ष्णया धृग स्वयं स यक्ष्मम् हृदये निधत्त आपयदीम् होत्राभिरृतावाः सौराधतो नहुषोदम् सजोतः शर्धस्तरो नराङ्गूर्तश्रवाः विसृष्टरादिर्यादिबाह्यसृत्वा विश्वासु पृत्सुतमिच्छूराः अधग्मन्ता नहुषो हवम् सूरे श्रोता राजानो अमृतस्य मन्द्राः नभोजुभोजन्निरवस्य राधः प्रशस्तये महिना रथवते एतम् शर्धम् धामयस्य सूरेरित्यवोचन्दशतयस्य नंशे द्युम्नानि येषु वसुताः तीरारम् विश्वे सन्वन्तु प्रभृतेषु वाजम् मन्दामहे दशतयस्य दासेर्द्विर्यत्पञ्च बिभ्रतो यन्त्यन्नाः किमिष्टाश्व इष्टरश्मिरेतरीशारासस्तरुषरञ्जतेर्न हिरण्यकर्णम् मणिग्रीवमर्णस्तन्नो विश्वे परिवस्यन्तु देवाः अर्योगिनः सद्य आजग्मुशीलोऽस्राश्चाकन्तुभयेष्वस्मे चत्वारो मामशर्षारस्य शिश्वस्त्रयो राज्ञायवसस्य जिष्णोः रथो वाम् मित्रावरुणादीर्घाप्सास्योमगभस्तिः सूरो नाद्यौत् रथो दक्षिणायायोज्यैनम् देवासो अमृतासो अस्थुः कृष्णादुदस्थादर्याविहायाश्चिकित्सन्ते मानुषाय क्षयाय पूर्वा विश्वस्माद्भुवनादबोधिजयन्ते वाजम् बृहति समुद्रे उच्चाव्यख्यद्युवतिः पुनर्भूरोषागन् प्रथमा पूर्वभूतौ यदद्यभागम् विभजासि नृभ्य उषोः देवि मर्त्यत्रा सुजाते देवो नो अत्र सविता नमोनानागसो वोचति सूर्याय ग्रहम् ग्रहमहनायात्यच्छाः दिवे दिवे अधिनामा दधाना सिषाः सन्तीत्योतना शश्वदागारग्रमग्रविद्भजते वसूनाम् भगस्य स्वसा वरुणस्य जामिरुषः सूनृते प्रथमाजरस्व पश्चासदख्यायो अगस्य धाता जये मतम् दक्षिणया रथेन उदीरताम् सूनृता उत्पुरम् धेरुदग्नयः शुशुचानासो अस्थुः
स्वाहावसो नितमसापगूढाविष्कृण्वन्त्युषसो विभातीः अपान्यदेत्यभ्या अय्यदेति विषुरूपे अहनि सञ्चरेते परीक्षितोस्तमो अन्यागुहाकरद्यौ दुषाशोषुजतारथेन सदृशीरद्यसदृशी दुष्वो दीर्घं सजन्ते वरुणस्य धाम अनवद्यास्त्रिंशतं योजनान्येकैकाक्रतुं परियन्ति सद्यः जानत्यह्नः प्रथमस्य नाम शुक्रा कृष्णादजनिष्टश्वितीजी ऋतस्य योषानमिनादिधामाहरहर्निष्कृतमाचरन्ति कन्येव तन्वा आशासदानाङ्गेषि देवि देवमियक्षमाणम् संस्मयमाना युवतिः पुरस्तादाविर्वक्षांसि कृणुषे विभाति सुसङ्काशा मातृमृष्टे वयोषा विस्तन्वम् कृणुषे दृशेकम् भद्रा त्वमुषो वितरम् यच्छन तत्ते अन्या उषसो नशन्त अश्वावतीर्गोमतीर्विश्ववा रायतमाना रश्मिभिः सूर्यस्य पराचयन्ति पुनराचयन्ति भद्रानामवहमाना उषासाः ऋतस्य रश्मिमनुयच्छमाना भद्रम् भद्रम् गतुमस्मासु धेहि उषो नो अद्य सुखभाव्युच्छास्मासु रायो मघवत्सु च स्युः उषा उच्छन्ति समिधाने अग्ना उद्यन् सूर्य उर्विया ज्योतिरश्रेत् देवो नो अत्र सवितान्वर्थम् प्रासावेद्विपत्प्रचतुष्पदित्यै अमिनति दैव्यानि व्रतानि प्रमिनति मनुष्या युगानि ईयुषीणामुपमा शश्वतीनामायतीनाम् प्रथमोषाव्यद्यौत् एषा दिवो दुहिता प्रत्यदर्शि ज्योतिर्वसाना समना पुरस्तात् ऋतस्य मन्वेति साधु प्रजानति वनदिशो विनादि उपो अदर्शि शुञ्चुवो नवक्षो नोथा इवाविरकृतप्रियाणि आत्मसन्नसतो बोधयन्ति शश्वत्तमागात् पुनरेयुषीणाम् पूर्वे अर्थे रजसो अब्जस्य गवाञ्जलित्र्यकृतप्रकेतुम् युप्रथते वितरम् वरीय ओभा वृणन्ति पित्रोरुपस्थाः एवे देशा पुरुतमादृशे कन्नाजामिन्न परिवृणक्ति जामिम् अरेपसा तन्वा आशासदानानार्भादीशते नमो विभाति अभ्रातेव पुंसदेति प्रतीचीकर्तारुगिव सनजेतनानाम् जायेव पत्य उशती सुवासाः उषाहस्रेव निरिणीते अप्साः स्वसा स्वस्रेज्यायस्यैयोनिमारैकपैत्यस्याः प्रतिचक्ष्येव यच्छन्ती रश्मिभिः सूर्यस्याञ्जङ्पे समनगा इव प्राः आसाम् पूर्वाः सामहसु स्वसृणामपरा पूर्वामभ्येति पश्चात् ताः प्रत्नपन्नम् व्यसेर्नूनमस्मे रेवदुच्छन्तु सुदिनाः उषासाः प्रबोधयोषः प्रणतो मघोऽन्यबुध्यमानाः पणयः सन्तु रेवदुच्छमघवद्भ्यो मघोनिरेवत्स्तोत्रे सूनृते जारयन्ति अवेयमश्वैद्युपतिः पुरस्ताद्युङ्क्ते गवामरुणानामनीकम् विनूनमुच्छादसति प्रकेतुर्ग्रहम् ग्रहमुपतिष्ठाते अग्निः उत्तेवयश्चिद्वसतेरपप्तन्नरश्च येऽपि तुभाजोऽव्युष्टौ अमासते वहसि भूरि वाममुषो देवि दाशुषे मर्त्याय अस्तोढ्वम् स्तोम्या ब्रह्मणा मे वीवृधध्वमुषतीरुषासः युष्माकम् देवीरवसासनेम सहस्रिणम् च शतिनम् च वाजम् प्रातारत्नम् प्रातरित्वा दधाति तम् चिकित्वान् प्रतिगृह्यानि धत्ते तेन प्रजाम् वर्धयमान आयूरायस्पोषेण सजते सुवीराः सुगुरसत्सु हिरण्यस्वश्वो बृहदस्मै वय इन्द्रो दधाति
यस्त्वायन्तम् वसुना प्रातरित्वो मुक्षीजये पपदिमुत्सिनाति आयमद्य सुकृतम् प्रातरिच्छन्निष्टेः पुत्रम् वसुमतारथेन अंशोः सुतम् पायजमत्सरस्य क्षयद्वीरम् वर्धय सूनृताभिः उपक्षरन्ति सिन्धवो मयो भुव ईजानम् च यक्ष्यमाणम् च धेनवाः पृणन्तम् च वपुरिम् च श्रवस्य वो घृतस्य धारा उपयन्ति विश्वताः नागस्य पृष्ठे अधितिष्ठति श्रितो यः पृणाति सह देवेषु गच्छति तस्मा आपो घृतमर्णन्ति सिन्धवस्तस्मा इयम् दक्षिणा पिन्वते सदा दक्षिणावताभिदिमानि चित्रा दक्षिणावतान् दिवि सूर्यासः दक्षिणावन्तो अमृतम् भजन्ते दक्षिणावन्तः प्रतिरन्त आयुः मा पृणन्तो दुरितमेन आरन्माजारिषुः सूरयः सूरतासाः अन्यस्तेषाम् परिधिरस्तु कश्चिदपृणन्तमभिसंयन्तु शोकाः अमन्तात् सोमान् प्रभरे मनीषा सिन्धावधिक्षियतो भाव्यस्य यो मे सहस्रममिमीत सवानतोऽर्तो राजाश्रव इच्छमानः शतम् राज्ञो नाधमानस्य निष्काञ्छतमश्वान् प्रयतान् सद्य आदम् शतम् कक्षीवाङ्मसुरस्य गोनाम् विश्रवोजरमाततान उपमास्यावास्मनयेन दत्ता वधूमन्तो दशरथासो अस्थुः षष्टिः सहस्रमनुगव्यमागात्सनत्कक्षीवाङ्गभिविद्वे अह्ना चत्वारिंशद्दशरथस्य शोणाः सहस्रस्याग्रे श्रेणिम् नयन्ते मदच्युतः कृशनावतो हत्यान् कक्षेमन्त उदमृक्षन्त वज्राः पूर्वामनुप्रयति माददेवस्त्रीन् युक्ताम् अष्टावरिधाय सोगाः सुबन्धवो ये विश्या इव पुरा अनुस्वन्तः श्रववीषन्त वज्राः आगतिता परिगथिता याकशीके वजङ्गहे ददादिवह्यं यादुरीयाशूनाम् भोज्याः शता उपोमे परामृषमामे दभ्राणि मन्यथाः सर्वाहमस्मि रोमशाकन्धारीणामिवाभिका अग्निम् होतारम् मन्येदास्वन्तम् वसुम् सूरुम् सहसो जातवेदसम् विप्रन्न जातवेदसम् य ऊर्ध्वया स्वध्वरो देवो देवाच्या कृपा हृतस्य बिभ्राष्टिमनुवष्टिशोचिषा जुह्वानस्य सर्पिषाः यजिष्ठन्त्वा यजमानाहुवे मज्येष्ठमङ्गिरसाम् विप्रमन्मभिर्विप्रेभिः शुक्रमन्मभिः परिज्मानमिवद्याम् होतारम् चर्षणीनाम् शोचिष्के संवृषणय्यमिमा विशः प्रावन्तु जूतये विशाः स हि पुरोचिदोजसा विरुक्मतादीद्या नो भवति द्रुहन्तरः परशुर्न द्रुहन्तरः वीळुचिद्यस्य समृतौ श्रुवद्वने वयत् स्थिरम् विश्रामाणो यमते नायते धन्वासः नायते दृढाचिदस्मा अनुदुर्यथा विदेते जिष्ठाभिररटिभिर्दाष्ट्यवसेऽग्नयेदाष्ट्यवसे प्रयः पुरोणिगाहते तक्षद्वने एव शोचिषा स्थिराचिदन्नानिरिणात्योजसा निस्थिराणि चिदोजसा तमस्य वृक्षमुपरासु धीमहि नक्तय्यः सुदर्शतरो दिवातरादप्रायुषे दिवातरात् आदस्यायुर्ग्रहणवद्वेणुशर्मनसूनवे भक्तमभक्तमवोऽप्यन्तो अजराः अग्नयोऽप्यन्तो अजराः स हि शर्थो न मारुतन्तु विश्वनिरप्रस्वती शूर्वराः स्विष्टनिरार्तना स्विष्टनीः आदद्धव्यान्यादतिर्यज्ञस्य केतुरर्हणाः अधस्मास्य हर्षतो हृषीवतो विश्वे दुषन्तपन्थान्नरः शुभेन पन्थाः विदायदीङ्गीस्तासो अभिद्यवो नमस्यन्त उपवोचन्त भृगवो मथ्नन्तो दाशा भृगवः अग्निरीशे वसूनाम् शुचिर्योधर्निरेषाम् प्रियाम् अभिधीङ् नृपनिषेष्टमेधिरः
विश्वासां त्वा विशाम्पतिं हवामहे सर्वासां समानं दम्पतिं भुजे सत्यगिर्वाहसं भुजे अतिथिं मानुषाणां विदुर्नयस्यासया अमी च विश्वे अमृताः स आवयो हव्या देवेष्वावयाः त्वमग्ने सहसा सहन्तमश्युष्मिन्तमो जायसे देवतातये रयिर्न देवतातये शुष्मिन्तमोहिते मदोद्युम्निन्तमृतक्रतुः अधस्माते परिचरन्त्यजरसृष्टिवानो नाजल प्रवो महे सहसा सहस्वत उषर्बुधे पशुषेनाग्नये स्तोमो बभूद्वग्नये प्रतियतीं हविष्मान् विश्वासुक्षासु जोगुहे अग्रे रेपो न जलतर्षूणाञ्जोर्निर्होतर्षूणाम् सहो नेदिष्ठन्त दृशानाभराग्ने देवेभिः सजनाः सुचेतुनाः महोराजः सुचेतुनाः महिषविष्ठनस्कृति सञ्चक्षे भुजे अस्यै महिस्तोत्रभ्यो मघवन् सुवीर्यं मथे रुद्रो न शवसा अयञ्जायतमनुषोधरी मणिहोता यदिष्ठ उषिजामनोरथमग्निस्वमनोरथम् विश्वसृष्टिः सखीयते रयिरिव श्रवस्यते अलब्धो होता निषदधिरस्पदे परिवीत इडस्पदे तय्यज्ञसाधमपि वातयामस्य तस्य पथा नमसा हविष्मता देवता आदा हविष्मता स न ऊर्जामुपाभृत्यया कृपा न जूर्यति यं मातरिष्वामनवे परावतो देवं भाः परावताः एवेन सद्यः पर्येति पार्थिवं मुहुर्गीरेतो वृषभः कनिक्रदद्दधत्रेतः कनिक्रदत् शतं चक्षाणो अक्षभिर्देवो वनेषु दुर्वणीः सदो दधान उपरेषु सानुष्वग्निः परेषु सानुषो ससुक्रतुः पुरोहितो दमेदमेऽग्निर्यज्ञस्याध्वरस्य चेतति क्रत्वा यज्ञस्य चेतति कृत्वा वेधा इषु यते विश्वा जातानि पस्पशे यतो कृतश्रीरतिचिरजायतमन्भिर्वेधा अजायत कृत्वा यदस्य तविषेषु वृञ्जतेऽग्नेरवेण मरुतान्न भोज्ये शिराय न भोज्याः सहिष्मादानविन्वति वसूनाञ्च मग्ननाः सनस्त्रासदे दुरितादभिकृतः शंसादघादभिकृताः विश्वो विहाया अरतिर्वसुर्दधे हस्ते दक्षिणे तरणिर्नशिश्रथच्छवस्य जानशिश्रथत् विश्वस्मा इति शुध्यते देवत्राहव्यमोहिषे विश्वस्मा इत्सुकृते बालमृण्वत्यद्वाराभ्यृण्वति समानुषे वृजने शन्तमोहितो निर्यज्ञेषु चेन्यो न विष्पतिः प्रियो यज्ञेषु विष्पतिः सहव्यामानुषाणामिडाकृतानि पत्यते सनस्त्रासते वरुणस्य धूर्तेर्महो देवस्य धूर्तेः अग्निं होतारमीडते वसुधिरिं प्रियञ्जेदिष्ठमरतिन्येरिरे हव्यवाहन्येरिरे विश्वायुं विश्ववेदसम्भोतारय्यजतं कविम् देवासो रण्डमवसे वसूयवो गीर्भिरण्डं वसूयवाः यन्तं रथमिन्द्रमेधसादये पाकासन्तमिषिण प्रणयसि प्राणवद्यनयसि सद्यश्चित्तमभिष्टये करो वशश्च वादिनम् सास्माकमनवद्यतु जानवेधसामिमां वाचन्न वेधसाम् सश्रुति यस्मा पृतनासुकासु चिद्दक्षाय इन्द्रभरहूतये नृभिरसि प्रदूर्तये नृभिः यः शूरैः स्वा अस्सरितायो विप्रैर्वाजन्तरुता तमीशानास इरथन्तवाजिनम् वृक्षमत्यन्नवाजिनम् तस्मो हिष्मा वृषणम् पिन्वसि त्वचम् कञ्चिद्यावीररुम् शूरमर्त्यम् परिवृणक्षिमर्त्यम् इन्द्रो तदुभ्यम् तद्दिवे तद्रुद्राय स्वयशसे मित्राय वोचम् वरुणाय सप्रथः सुमृळीकाय सप्रथाः अस्माकम् व इन्द्रमुष्मसीष्टये सखायम् विश्वायुम् प्रासहंयुजम् वादेषु प्रासहंयुजम्
अस्माकम् ब्रह्मोदये वा पृत्सुषुकासुचित् न हि त्वा शत्रुस्तरते स्तृणोषियम् विश्वम् शत्रुम् स्तृणोषियम् निशो नमातिमलिङ्गयस्य चित्ते जिष्ठाभिररणिभिर्नोतिभिरुग्राभिरुग्रोतिभिः नेषिनो यथा पुराणेनाशूरमन्यसे विश्वानि पूरोरपपर्षिवह्निरासावह्निर्नो अच्छा प्रतद्वोचेयम् भव्यायेन्दवे हव्यो नय इषवान्मन्मरेजति रक्षोहामन्मरेजति स्वयम् सो अस्मदानिदो वधैरजेतदुर्मतिम् अवस्रवेदघशम् सोऽवतरममक्षुद्रमिव स्रवेत् वनेम तद्धोत्रयाचितन्त्याः वनेम रयिम् रयिवः सुवीर्यम् रण्वम् सन्तम् सुवीर्यम् दुर्मन्मानम् सुमन्तुभिरेमिषावृचीमहि आसत्याभिरिन्द्रम् द्युम्नहूतिभिर्यजत्रम् द्युम्नहूतिभिः प्रप्रावो अस्मे स्वयशोभिरूते परिवर्ग इन्द्रो दुर्मतीनाम् तरीमम् दुर्मतीनाम् स्वयम् सारिषयच्छेया न उपेशे अत्रैः हतेम सन्नवक्षति क्षिप्ताजोर्निर्न वक्षति तन्न इन्द्रराया परेणसा याहि पथाम् अनेहसाः पुरोयाह्य रक्षसाः सजस्वनः पराकः सजस्वास्तमीकः पाहि नो दूरादारादभिष्टिभिः सदा बाह्यभिष्टिभिः त्वन्न इन्द्रराजा तरूषसोऽग्रम् चित्वा महिमा सक्षदवसे महे मित्रम् नावसे ओजिष्ठत्रातरवितारथम् कञ्चिदमर्त्य अन्यमस्मद्रिषेः कञ्चिदत्रिवोरिरिक्षन्तञ्चिदत्रिवः पाहि न इन्द्रसुष्टुतश्रितो वजाता सदमिद्दुर्मतीनाम् देवः सन्दुर्मतीनाम् अन्तापापस्य रक्षसस्त्राता विप्रस्य मामतः अथा हि त्वा जनिता जीजनद्वसो रक्षोहणम् त्वा जीजनद्वसो एन्द्रयाह्युपनः परावतो नायमच्छा विदथानि वसत्पतिरस्तम् राजे वसत्पतिः हवामहे त्वा वयम् प्रयस्वन्तः सुते सचाः पुत्रासो न पितरम् वाजसातये मह्निष्ठम् वाजसातये पिबा सोममिन्द्रसुवानमद्रिभिः कोशेन सिक्तमवतन्नवंसकस्तादृशाणो नवंसकः मदाय हर्यतायते तु विष्टमाय धायसे आत्वा यच्छन्तु हरितो न सूर्यमहाविश्वेव सूर्यम् अविन्दद्दिवो निहितम् गुहानिधिम् वेर्नगर्भम् परिवीतमश्मन्यनन्ते अन्तरश्मनि व्रजम् वज्रीगवामि वसिषाः सन्वङ्गिरस्तमः अपावृणोदिश इन्द्रः परीवृता द्वार इषः परीवृताः तादृहानो वज्रमिन्द्रो गभस्त्योः क्षत्मेव दिग्मवसनाय संश्यत हि हत्याय संश्यत संविव्यानवोजसा शवोभिरिन्द्रमज्मनाः तष्टेव वृक्षम् वलिनो निवृश्चसि परश्वेव निवृश्चसि त्वम् वृथा नद्य इन्द्रसर्तवेच्छाः समुद्रमसृजो रथाङ्गिव वाजयतो रथाङ्गिव इतभूतिरयुञ्जत समानमर्थमक्षितम् तेनोरिव मनवे विश्वदोहसो जनाय विश्वदोहसः इमान् ते वाचम् वसूयन्त आयवो रथन्नवीरस्वपाः अतक्षिषुः सुम्नाय त्वामतक्षिषुः शुम्भन्तो जेन्यै यथा वाजेषु विप्रवाजिनम् अद्यमिव शवसे सातये धना विश्वाधनानि सातये भिनत्पुरो नवतिमिन्द्रपूरवे दिवो दासाय महिदाशुषे धृतो वज्रेण दाशुषे धृतो अतिशिग्वाय शम्बरम् गिरेरुग्रो अवाभरत् महोधनानि दयमानवोजसा विश्वाधनान्योजसा इन्द्रः समत्सु यजमानमार्यम् प्रावद्विश्वेषु शतमूतिराजिषु स्वर्मीळ्येष्पाजिषु मनवेशासदौ रतान्वजम् कृष्णामरन्धयत् धक्षन्न विश्वम् दर्शाणमोषति न्यर्षसा नमोषति सूरश्चक्रम् प्रबृहज्जात ओजसा प्रवित्वे वाचमरुणो मुषायति शान आमुषायति उशनायत्परावतो जगन्नूतये कवे
सुम्नानि विश्वामनुषेव दुर्मणिनः विश्वेव दुर्मणिः स नो नव्येभिर्वृषकर्मन्नुक्थैः पुरान्दर्तः पायुभिः पाहि शक्मैः दिवो दासेभिरिन्द्रस्तवानो वा पृथीथा अहोभिरिमद्यौः इन्द्राय इत्यौरसुरो अनम्नतेन्द्राय महे पृथिवीवरीमभिर्जुम्नसा तावरीमभिः इन्द्रम् विश्वे सजोषसो देवासो दधिरे पुरः इन्द्राय विश्वासवनानि मानुषा रातानि सन्तु मानुषा विश्वेषु हित्वा सवनेषु तुञ्जते समानमेकम् वृषमण्यवः पृथक् स्वस्य निश्यवः पृथक् रन्ध्वानावन्नपर्षणिम् शोषस्य धुरिधीमहि इन्द्रन्न यज्ञैश्चितयन्त आयवस्तोमेभिरिन्द्रमाजवाः वित्वा ततस्रे मिथुना अवस्यवो व्रजस्य सातागव्यस्य निःसृजः सक्षन्त इन्द्रनिःसृजाः यद्गव्यन्ताद्वाजना स्वा हर्यन्ता समूहसि आविष्करिकृद्वृषणम् स चाभुवम् वज्रमिन्द्र स चाभुवम् विदुष्टे अस्य वीर्यस्य पूरवः पुरो यदिन्द्रशारदीरवातिरः सा सहानो अवातिरः शासस्तमिन्द्रमर्त्यमयज्जुम् शवसस्पदे महीममुष्णाः पृथिवीमिमा अपो मन्दसान इमा अपः आदित्ये अस्य वीर्यस्य चर्किरन्मदे शोषन्नुषियो यदाविथ सखीयतो यदाविथ चकर्थकालमेभ्यः प्रतनासु प्रवन्तवे ते अन्यामन्यान्नद्यम् सनिष्णतः श्रवस्यन्तः सनिष्णत उतो नो अस्याक्षसो ऋषेतह्या अर्कस्य बोधिहविषो हवीमभिस्पर्शाता हवीमभिः यदिन्द्रहन्तवे वृथो वृषा वज्रिञ्चिकेतसि आमे अस्य वेधसो नवीयसो मन्मश्रुति नवीयसः त्वन्तमिन्द्रवावृधानो अस्मयुरमित्रयन्तम् तु विजातमर्त्यम् वज्रेण शूरमर्त्यम् जहियो नो अघायति शृणुष्व सुश्रवस्तमः पृष्टन्नयामन्नपभूतु दुर्मतिर्विश्वापभूतु दुर्मतिः त्वया वयम् मघवन्पूर्व्येधन इन्द्रत्वोताः सा सह्यामपृतन्यतो वनुजामवनुष्यतः नेदिष्ठे अस्मिन्न हन्यधिवोचानुसुन्वते अस्मिन् यज्ञे विजये मा भरे कृतम् वा जयन्तो भरे कृतम् स्वर्जेशे भर आप्रस्य वक्मन्युषर्बुधः स्वस्मिन्नञ्जसि प्राणस्य स्वस्मिन्नञ्जसि अहन्निन्द्रो यथा विदेशीर्ष्णाशीर्ष्णो भवाद्याः अस्मद्राते सध्यक् सन्तु रातयो भद्रा भद्रस्य रातयाः तत्तु प्रयः प्रत्नथा तेषु शुक्पनै यस्मिन् यज्ञे वारमकृण्वदक्षयमृतस्य वारशिक्षयम् विदद्वो चेरथद्विदान्तः पश्यन्ति रश्मिभिः सखाविदे अन्निन्द्रो गवेषणो बन्धुक्षिभ्यो गवेषणः नो इत्थाते पूर्वथा च प्रवाच्ययदङ्गिरोभ्यो ऋणोरपौरजमिन्द्रशिक्षन्नपौरजम् अयिभ्यः समान्यादिशास्मभ्यञ्जेषि योत्सि च सुन्वद्भ्यो रन्धया कञ्चिदौरतम् हृणायन्तम् चिदौरतम् संयज्जनान् क्रतुभिः शूर ईक्षयद्धने हिरेतरुषन्तः श्रवस्य प्रयक्षन्तः श्रवस्य वाः तस्मादुः प्रजापतिर्बाधे अर्चन्त्योजसा इन्द्र ओक्यन्दिति सन्तधीतयो देवाङ्गच्छानधीतयाः युवन्तमिन्द्रापर्वता पुरो युधायो नः पृतन्यादपतन्तमिद्धतम् वज्रेण दन्तमिद्धतम् दूरे चत्तायच्छन् सद्गहनं यदि नक्षत् अस्माकम् शत्रून् परिशूर विश्वतो धर्मादर्शिष्टविश्वताः पुहे पुनः विरोधसि ऋतेन द्रुहो दहामि सम्महीरनिन्द्राः अभिवलग्य यत्र हता अमित्राः वैरस्थानम् परितृह्णा अशेरन् अभिवलग्याचिदद्रिवः शीर्षायातुमतीनाम् छिन्धिवटूरिणा पदा महावटूरिणा पदा अवासाम् मघवञ्जहि शर्धो यातुमतीनाम् वैरस्थानके अर्मके महावैरस्थे अर्मके
यासान् तिस्रः पञ्चाशतोऽभिर्लङ्गैरपावपः तत्सुते मनायति तकत्सुते मनायति विशङ्गवृष्टिमम् हृणम् पिशाचिमिन्द्रसंवृण सर्वम् रक्षो निबर्हय अमर्मः इन्द्रदादृहि श्रुतेन शुशोचहिद्यौः क्षानभीषाम् अद्रिवो दृढान्नभीषाम् अद्रिवः शुष्मिन्तमो हि शुष्मिभिर्वधैरुग्रेभिरीयसे अपूरुषघ्नो अप्रतीतशूरसत्तभिस्त्रिसप्तैः शूरसत्तभिः वनोति हि सुन्वन् क्षयम्बरेण सः सुन्वानो हिष्मायजत्यवद्विषो देवानामवद्विषाः सुन्वान इत्सिषा सति सहस्राः वाज्यवृतः सुन्वानायेन्द्रो ददात्याभुवम् रयिम् ददात्याभुवम् आत्वाजुवोरारहाणा अभिप्रयो वायो वहन्दिह पूर्वपीतये सोमस्य पूर्वपीतये ऊर्ध्वा ते अनुसूदृता मनस्तिष्ठतु जानति नियुत्पतारथेनायाहि धावने वायो मखस्य धावने मन्दन्तु त्वा मन्दिनो वाजविन्दवोऽस्मत्क्राणा सस्सुकृता अभिद्यवो गोभिः क्राणा अभिद्यवः यद्धक्राणा इदद्धे दक्षम् सचन्दहूतयाः सद्ध्रीजीना नियुतो दावनेधिय उपब्रुवत ईन्धियाः वायुर्युङ्क्ते रोहिता वायुररुणा वायुरथे अजिरातुरिवोळ्हवे वरिष्ठातुरिवोळ्हवे प्रबोधया पुरन्धिञ्जार आससतीमिव प्रजक्षय रोदसी वासयोषसश्रवसे वासयोषसाः तुभ्यमुषासश्रुतयः परावति भद्रावस्त्रादन्वतेनं सुरश्मिषु चित्रानं येषु रश्मिषु तुभ्यं धेनुः सपर्दुःखा विश्वावसूरिगोहते अजनयो मरुतो भक्षणाभ्यो दिव आवक्षणाभ्यः तुभ्यं शुक्रासश्रुतयस्तुरण्यवो मदे शूग्रा इषणन्तपूर्वण्यपामिषन्तपूर्वणि त्वान्सारीरसमानो भगमीड्डेदक्ववीये त्वम् विश्वस्माद्भुवनाद्वासि धर्मणा सूर्याद्वासि धर्मणा त्वन्नो वायवेषामपूर्व्यः सोमानाम् प्रथमः पीतिमर्हसि सुतानाम् पीतिमर्हसि उतो विहुत्मतीनाम् विशाम्बपर्जुषीणाम् विश्वा इत्येतेन वो दुह्र आशिरम् घृतम् दुह्रत आशिरम् स्तीर्णम् बर्हिरुपनो याहि वीतये सहस्रेण नियुता नियुत्पते शतिनीभिर्नियुत्पते तुभ्यम् हि पूर्वपीतये देवा देवायये विरे प्रदे सुतासो मधुमन्तो अस्थिरन्मनायक्रत्वे अस्थिरन् तुभ्यायम् सोमः परिपूतो अत्रिभिस्पार्हावसानः परिकोशमर्षति शुक्रावसानो हर्षति तवायम् भाग आयुषु सोमो देवेषु हूयते वहवायो नियुतो याह्यस्मयुर्जुषाणो याह्यस्मयुः आनो नियुद्धिष्यतिनीभिरध्वरम् सहस्रिणीभिरुपयाहि वीतये वायो हव्यानि वीतये तवायम् भागऋत्विजः सरश्भिः सूर्ये सजा अतर्युभिर्भरमाणा अयम् सतवायो शुक्रा अयम् सदा आवाम् रथो नियुत्वान् वक्षतवसेभिः प्रयांसि सुधितानि वीतये वायो हव्यानि वीतये पिबतम् मध्वो अन्धसः पूर्वपेयम् हिवाम् हितम् वायवाचन्द्रेण राधसागतमिन्द्रश्च राधसागतम् आवान्धियो मृत्युरध्वराङ्गुपेममिन्दुम् वर्मृजन्तवाजिनमाशुमत्यन्नवाजिनम् तेषाम् पिबतमस्मयो आनो गन्तमिहोत्या इन्द्रवायुसुतानामद्रिभिर्युवम् मदाय वाजदायुवम् इमे वाम् सोमा अप्स्वासुता इहाध्वर्युभिर्भरमाणा अयम् सतवायो शुक्रा अयम् सत एते वामभ्यसृक्षततिरः पवित्रमाशवाः युवायवोतिरोमाण्यव्यया सोमासो अत्यव्यया अतिवायो सतो याहि शश्वतो यत्र ग्रावा वदति तत्र गच्छतम् गृहमिन्द्रश्च गच्छतम् विसोनृता ददृशेरीयते कृतमापूर्णया नियुता याथो अध्वरमिन्द्रश्च याथो अध्वरम्
अत्राहदद्वहे चेवध्व आहुतीयमश्वत्थमुपतिष्ठन्त जायवोऽस्मे ते सन्तु जायवाः सा गङ्गावः सुवते पच्यते यवो न ते वाय उपदस्यन्ति तेन वो नापदस्यन्ति तेन वाः इमे ये ते सुवायो बाह्वो यशोऽन्तम् नदीते पतयन्त्युक्षणो महिव्रातन्त उक्षणाः तन्वञ्चिद्ये अनाशवो जीराश्चिदगिरौकसः सूर्यस्येव रश्मयो दुर्नियन्तवो हस्तयोर्दुर्नियन्तवः प्रसुज्येष्ठन्निचिराभ्याम् बृहन्नवो हव्यम् मतिम् भरता मृणयद्भ्याम् स्वादिष्ठम् मृणयद्भ्याम् तासम्राजा घृतासुते यज्ञे यज्ञ उपस्तुता अथैनोः क्षत्रन्न कुतश्च नादृशे देवत्पन्नोचितादृशे अदर्शिकातुरुरवेवरीयसि पन्था ऋतस्य समयम् स्तरश्मिभिश्चक्षुर्भगस्य रश्मिभिः युक्षम् मित्रस्य साधनमर्यम् नो वरुणस्य च अथा दधाते बृहदुध्या अम्बय उपस्तुत्यम् बृहद्वयाः ज्योतिष्मदीमदितिम् धारयत्क्षितिम् स्वर्वतीमासचेते दिवे दिवे जागृहांसा दिवे दिवे ज्योतिष्मत्क्षत्रमाशाते आदित्यादानुनस्पती मित्रस्तयोर्वरुणो यातयज्जनोर्यमायातयज्जनः अयम् मित्राय वरुणाय चन्द्रमः सोमो भूद्भवपानेष्वाभगो देवो देवेष्वाभगः तम् देवासो जुषेरत विश्वे अद्य सजोषसः तथा राजानाकरतो यदीमहर्ता बाणाय धीमहे यो मित्राय वरुणायाविधज्जनो नर्वाणन्तम् परिपातो अम्हसोदाश्वाम् सम्मर्तमंहसः तमर्यमाभिरक्षत्रिजूयन्तमनूव्रतम् मुक्तैर्य एनोः परिपोषतिम् व्रतम् स्तोमैरापोषतिम् व्रतम् नमो दिवे बृहते रोदसीभ्याम् मित्राय वोचम् वरुणाय मीळ्हुषे स्मृळीकाय मीळ्हुषे इन्द्रमग्निमुपस्तुहिद्युक्षमर्यमणम् भगम् योग्जीवन्तः प्रजया सचेमहि सोमस्योति सचेमहि ऊती देवानाम् वयमिन्द्रवन्तो वंसीमहि स्वयशसो मरुद्भिः अग्निर्मित्रो वरुणः शर्मयम् सन्तदश्याममघवानो वयम् च इति द्वितीयाष्टके प्रथमोऽध्यायः।